धर्मशास्त्रे नमः मंडल दीक्षा प्रयुक्त विशेष नित्य पंचामृत स्मरणाख्यं कर्मणि अनुदिने स्वामिनः प्रारंभदिने विशेष पंचामृत स्मरणाख्यं कर्मणि तदादौ विशेषाराधनं करिष्ये। ओम भगवतो बलेन भगवतो वीर्येण भगवतस्तेजसा भगवतः कर्मणा भगवतानुगृहीतो भगवतानुध्यातो भगवन्त्यात्मा भगवतः कर्म करिष्यामि भगवानुमन्यतां प्रणामं समर्पयामि प्रार्थनां समर्पयामि। वायवस्तदेवो वस्विदा प्रार्थयतु श्रेष्ठतमायकन्मनाप्यायध्वमध्या देवभागमूर्त्यस्पदे पयस्पदे प्रजापतीरणमेवायक्ष्मामावस्तेन ईशमादशंसोर्तस्य हेतिः परिवो वृणक्तध्रुवा अस्मिन् गोदौ स्याद्वह्नेर्यजमानस्य पशून् पाहि। श्रीधर्मशास्त्रे नमः पंचामृतस्मरणाख्यं कर्मणि लघुन्यासपूर्वक एकवारुद्रः पारायणपूर्वक मणिकण्ठस्वामिनः पंचामृतस्मरणं च करिष्ये। ओम अथात्मानकं शिवात्मानकं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्गं नागयज्ञोपवीतिनं व्याघ्रचर्मोर्यय्यवरेण भयप्रदं कमण्डलं लक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणं वृषस्कन्धसमारूढं उमादेहार्धधारिणम् अमृतेनालुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो वचनमारभेत्। रुद्रस्नानाभिषेकं आदिदेव तीर्थे स्नात्वा उदयते शुचिप्रयतो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वात् देवता स्थापयेत्। प्रजनने ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु बाह्वोरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठन्तु वक्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोरुद्रादित्यो तिष्ठेतां कर्णयोरश्विनौ तिष्ठेतां ललाटे रुद्रास्तिष्ठन्तु मूर्ध्यामादित्यास्तिष्ठन्तु श्रीमहादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतशूली तिष्ठतु पार्श्वयो शिवाशङ्करो तिष्ठेतां सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतो अग्निज्वालामाला परिवृतास्तिष्ठन्तु सर्वेषु अङ्गेषु सर्वा देवताः तिष्ठन्तु मां रक्षन्तु सर्वान् भक्तजनान् रक्षन्तु। अग्निर्मे वाजिष्ठितः वाग्हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि वायुर्मे प्राणे स्थितः प्राणो हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषि स्थितः चक्षुर्हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि ईशो मे श्रोत्रे स्थिताः श्रोत्रकं हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि आपो मे रजसि स्थिताः रेतो हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे स्थिताः शरीरकं हृदये हृदयं मयि अमृते अमृतं ब्रह्मणि ओषधिवनस्पतयो मे लोमसु स्थिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि इन्द्रो मे बले स्थितः बलं हृदये हृदयं मयि अमृते
अमृतं ब्रह्मणि पर्जन्यो मे मूर्धनिश्रः मूर्धादये हृदयमयि अमृते अमृतं ब्रह्मणि ईशानो मे मन्योषितः मन्यो हृदये हृदयमयि अमृते अमृतं ब्रह्मणि आत्मा आत्मनिश्रः आत्मा हृदये हृदयमयि अमृते अमृतं ब्रह्मणि पुनरात्मा पुनरायुरागात् पुनः प्राण पुनराभूतमागात् वैश्वानरो रश्मिर्वाहृदानः अन्तस्तिष्ठदमृतस्य गोपाः अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोर ऋषिः अनुष्ठुश्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषस्य एष रुद्रो देवता नमः शिवायेति बीजम् शिवशोधरायेति शक्तिः महादेवायेति कीलकम् श्रीसाम्ब सदाशिवप्रसादसिद्ध्यर्थे जपे विनियोगः प्रसादसिद्ध्यर्थे जपे विनियोगः ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः दर्शपूर्णमासात्मने तर्जनीभ्यां नमः चातुर्मास्यात्मने मध्यमाभ्यां नमः निरूढवशवन्दात्मने अनामिकाभ्यां नमः ज्योतिष्ठोमात्मने कनिष्ठिकाभ्यां नमः सर्वकृतात्मने करतलकरपृष्ठाभ्यां नमः अग्निहोत्रात्मने हृदयाय नमः दर्शपूर्णमासात्मने सदसे स्वाहा चातुर्मास्यात्मने शिखाय वशते निरूढवशवन्दात्मने कवचाय हुं ज्योतिष्ठोमात्मने नेत्रत्रयाय औषधे सर्वकृत्वात्मने नेत्राय विषधे भूर्भुवस्सुरोमिर्दिग्बन्धः ध्यानम् आपादारणमस्तलान्तमूलब्रह्माण्डमाविस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिरसत्पूर्णेन्दुवान्तामृतैः अश्लोकामृतमेकमीशमनिशं रुद्रानुवाकाञ्च पन्याये दीप्सितसिद्धये ध्रुवपदं विप्रो विषिञ्चे शिवम् ब्रह्माण्डव्याप्तनेहावसिमहिमनुजा भासमानाभुजङ्गैः कण्ठे ताराकपद्दार्कलितशशिखराश्चण्डकोदण्डहस्ताः त्रयक्षारुद्राक्षमासुरवपुषा शाम्भरामूर्तिभेदाः रुद्रा श्रीरुद्रसूक्तप्रकटितभगवान् प्रयच्छन्तु सौम्यम् ॐ गणान्वागणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतये नमः तञ्च मे मयश्च मे प्रियञ्च मे नु कामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ता च मे धर्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे नात्रञ्च मे सूश्च मे प्रसूश्च मे शीलञ्च मे लयश्च मर्दञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वञ्च मे न मित्रञ्च मे भयञ्च मे सुखञ्च मे शयनञ्च मे सूषा च मे सुदिनञ्च मे ॐ शान्ति शान्ति शान्तिः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यवौतो वैष्णवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या दैषु शिवतमा शिवं बभूव ते धनुः शिवा शरभ्याया तव तया नो रुद्रमृडया या ते रुद्र शिवा तनूरघोरा पापकाशिनी तया नस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः या विशुङ्गिरिशन्तहस्ते विभर्ष्यस्तवे शिवान् गिरित्रतान् कुरु माहिगुंसीं पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्चावदामसि यथा नः सर्वपि जगत यक्ष्मगुं सुमनासत् अग्रवोषदति भक्ता प्रथमो दैव्यो विशक् अहीगुश्च सर्वाञ्जं भयं सर्वाश्च यातु धान्यः असौ यस्ताम्रो वरुणौ तपभृत्सु मङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिता सहस्रशो वैशागुङ्गेण धीमहे असव्यो वसत्पति नीलग्रीवो विलोहितः उदैनं गोवा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्त्वानो हन्देभ्यो करन्नमः प्रमो
समुञ्चदन्वनस्वमुपयोराग्नियोज्याम् पराता भगवो भवान् आवदस्य धनुष्वं सहस्राक्षसेषुवे दिशेर्यशल्यानां मुखा शिवो नः सुमना भवान् विच्छन्दनःकपर्दिनो विशल्यो बाणवागुम्भुता अनेशन्नशेषव आकुलस्य निषङ्गतिः याते हेतुर्मीरुष्टमहस्ते बभूवते नमुः तयास्मान् विश्वदस्मैक्ष्मया परिपूजा नमस्ते अश्वायुधाय नाथदाय दृष्टवे उभाभ्याम् उदते नमो बाहुभ्यां तव धन्वने परिवेदन्वनो हेतिरस्मान् प्रणक्तु विश्वतः अधो ययुधिष्ठवाये अस्मन्निवेदितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमदेवदीनां पतये नमो नमो बब्लुषाय विव्याधिनीनां पतये नमो नमो हरिकेशायोपवीतिने पृष्ठानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय क्षेत्राणां पतये नमो नमः सूदाय अन्त्याय वनानां पतये नमो नमो रोहिताय स्तपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्मृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय क्रन्दय देवतीनां पतये नमो नमः कृष्णवीराय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिणे श्रुतिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते सायुनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः श्रीगाविभ्यो गिरागुंसभ्यो उष्णतां पतये नमो नमो सिमभ्यो रक्तञ्चरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीशिले गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमभ्यो धन्वानिभ्यश्च वो नमो नमः आधन्वानेभ्यः प्रतिधरानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विशुद्धभ्यश्च वो नमो नमोऽस्यभ्यो विद्यद्भ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो तावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विद्यन्तेभ्यश्च वो नमो नमः गणाभ्यः सृगम्भीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो प्रादेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः शत्रुभ्यः संगृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रणकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगयभ्यः स्वरिभ्यश्च वो नमो नमः श्वभ्यः श्वपतिभ्यश्च वो नमः